कामाक्षम नामधेयस्य श्रीहरि नामधेयस्य यमुना नामधेयस्य श्री तेजस नामधेयस्य हेयांश श्रीहेयांश नामधेयस्य सकुटुंब मानव आयुष आरोग्य प्रधर्म मयमानस्य सुमंगल युक्ता प्रद्वारा मम कुमारस्य आयुष आरोग्य प्रभव सकल विद्या प्रद्वारा सरस्वती अनुग्रहीत अभयांजलि समन्त अनुग्रह कृपा कटाक्षस्तु मम कुमारस्य आयुष आरोग्य प्रद्वारा अपमुच्च दोषनिवारण अपगंट दोषनिवारण अपव्य दोषनिवारण नरकोष निवारणार्थं आंजनेय समन्त परिपूर्ण कटाक्षरस्तु तदास्तु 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 पेरल गोत्रजी मानस्य रामसुब्बయ్య नामधेयस्य रत्नम नामधेयस्य कुसुमा नामधेयस्य వెంకటరామయ్య राम शेषय शेष मम यजमान शेषय नामधेयस्य सुलोचन नामधेयस्य नरेश नामधेयस्य दीर्घ नामधेयस्य मम यजमानस्य सुरेश नामधेयस्य नागेश नामधेयस्य मम यजमानस्य वेंकटरामయ్య नामधेयस्य अरुणा नामधेयस्य मम कुमार्त्यः वेंकटलावण्य नामधेयस्य मम यजमानस्य वेंकट गणेश नामधेयस्य सकुटं मम यजमानस्य श्रीहरि नामधेयस्य तनुज नामधेयस्य यशवंत नामधेयस्य असित नामधेयस्य मम सकुटं मान अवयान्धर प्रकृपाकटाक्षर अवयान्धरे सोंत प्रसाद हित्वर अवयान्धरे सोंत पूजां कर्मकरिष्ये ताकि नमस्कारं చేసుకోవాలి ఒకసారి अवयान्धरे सोंत पूजां कर्मकरिष्ये ओम गणानान्त्वा गणपतिं वामहे कविं कविनां भद्रवस्तवं देवराजं ब्रह्मणस्सुत आनसंनोदविश्यं श्री महागणाधिपतये नमः प्रणो देवी सरस्वती वाचे वीरवाद्रीवते दीना पवित्रे नमोतो श्री महागणस्पते नमः गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् ब्रह्मा तस्मै श्री गुरवे नमः देवयो नमः हरि ओम शांति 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 शांतिः अवयान्धरे स्वामी देवता नमः हरि ओम రైట్ సైడ్ లో ఇరిపోయింది కింద पुष्पं वेद पुष्पवान् प्रजावान् మళ్ళీ మన నిండుకొని బ్రేక్ కూడా రాకిచ్చింది వెనక బ్రేక్ पुष्पवान् प्रजावान् पशुमान् भवते ओम एवं वेद योपामायतनं वेद आयतनमां भवते अग्निर्वा अपामायतनम् आयतनमां भवते यो अग्निरायतनं वेद आयतनमां भवते आपो वा अग्निरायतनम् आयतनमां भवते एवं वेद योपामायतनं वेद आयतनमां भवते वायुर्वा अपामायतनम् आयतनमां भवते एवं वेद योपामायतनं वेद आयतनमां भवते योमस्य तपद आयतनं वेद आयतनमां भवते आपो वा अमुस्य तपद आयतनम् आयतनमां भवते योपामायतनं वेद आयतनं भवते चंद्रमा वा अपायतनम् आयतनं भवते यच्चंद्रमस आयतनं वेद आयतनमां भवते आपो वा चंद्रमस आयतनमां भवते एवं वेद योपामायतनं वेद आयतनमां भवते नक्षत्राणि वपामायतनम् आयतनमां भवते यो नक्षत्रमायतनं वेद आयतनमां भवते आपो वा नक्षत्राणामायतनम् आयतनं भवते एवं वेद योपामायतनं वेद आयतनमां भवते पर्जन्यो वामायतनम् आयतनमां भवते यत्पज्जन्नस्यायतनं वेद आयतनमां भवते आपो वा पज्जन्नस्यायतनम् आयतनमां भवते एवं वेद योपामायतनं वेद आयतनमां भवते संवत्सरो वा अपामायतनम् आयतनमां भवते यत्संवत्सरस्यायतनं वेद आयतनमां भवते एवं वेद योपामायतनं वेद एवं वेद योक्तुनां प्रतिष्ठितं वेद देवतिष्ठते राजाधिराजाय प्रसह्य साहिने नमो वै श्रवणाय पद्महे
समे कामान् कामकामाय मत्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायो ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुण्योरमिहं भूतेषु महायां विष्णुमूर्तिषु सम्यग्नः संवसटोकारस्थम् इन्द्रस्थं रुद्रस्थं विष्णुस्थं ब्रह्मस्थं प्रजापते अन्तताप आपो ज्योतिरसोमृतम् आमृतब्रह्मभूतवस्सरम् ईशानः सर्वविद्यानाम् ईश्वरभूतानां ब्रह्मादिपदब्रह्मणोदिपदब्रह्मा शिवो मे अस्तुदा शिवो सहस्रप्रमादेवी शतमूर्धाङ्कुरा सर्वगुप्तमर्गमेवापुं धूर्वादसम्पनासने नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम दादरदाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् मैथिल्यै च विद्महे रामभद्राय धीमहि तन्नो सीतादेवी प्रचोदयात् आञ्जनेयाय विद्महे पवनपुत्राय धीमहि तन्नो प्रचोदयात् अभयाञ्जनेय स्वामी देवताभ्यो नमः हरि ओम श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानस्ते रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानस्ते रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीरत्नागमं दशरथान्वजमप्रमेयं सीतापतिं रघुकुलान्वैरत्नदीपं आजानुबाहुं अरविन्दलायदाक्षं रामनिचाचरवनाचकरं नमामि रामचन्द्रप्रभुदेवताभ्यो नमः अभयाञ्जनेय स्वामिदेवताभ्यो नमः पादालहन्वयामि प्रपयामि आत्मयामि भूमिर्पयामि धीमन्दर्पयामि नैवेद्यमर्पयामि अभयाञ्जनेय स्वामिदेवताभ्यो नमः पादालहन्वयो मन्त्रपयामि ओम शांति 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 आंजनेय स्वामी देवताभ्यो नमः हरि ओम शांति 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 ओम आंजनेय आंजनेय मोहरेय ब्रह्म विष्णु ओम हिरण्यमात्रं वदो पूर्णं ददाति सुरव्योधानीके एकदा ब्रह्मणोपहारते एकदैव यजमानः युष्यते सम्राज्ञोऽद्यं वारिध्यमैराज्य महाराजमानवत्तमयं अभयाञ्जनेय स्वामिदेवताभ्यो नमः मङ्गलानन्दकर्पूरनीराजं दर्शयामि नीराजनन्तरं केशुद्धाञ्जलिम् आचमनपयामि आञ्जनेय विद्महे पवनपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् आञ्जनेय विद्महे पवनपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो